अभिवादे अहमस्मि नारायण दत्तमिश्रः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे आदौ प्रमुखाः वार्ताः। वित्तमन्त्रिपदासीना निर्मला सीतारामन् इत्यसौ अद्य राज्यसभायाम् अर्थसङ्कल्पपत्रमुद्दिश्य जातायाः चर्चायाः क्रमे प्रत्युत्तरं प्रदद्यात्। लोकसभायाम् औद्योगिकसम्बन्धसंहिता संशोधनविधेयकमपि स्यात् उपस्थापितम्। नवदिल्ल्यां केरलराज्यस्य नवनिर्वाचितानां भाजपा इत्येतस्य दलस्य पार्षदानां कार्यशाला समायोजनम्। अत्र केन्द्रीयगृहमन्त्रिणः अमितशाहस्य स्यात् सम्बोधनम्। संघस्य सुदृढीकरणाय प्रदद्यादसौ अत्र मन्त्रविशेषम्। बांग्लादेशे अद्य अस्ति आयोज्यमानं निर्वाचनं। 12 कोटितः अपि अधिकमतदातारः कुर्युः स्वमताधिकारप्रयोगं तत्र। मुख्या स्पर्धा अस्ति बीएनपी जमाते इस्लामी इत्येतयोः दलयोः मध्ये। परिणामघोषणा तावत् श्वः एव करिष्यते। इस्राएल देशस्य प्रधानमन्त्री नेतन्याहू इत्यसौ संयुक्तराज्य अमेरिकायाः राष्ट्रपतेः डोनाल्ड ट्रम्प इत्येतस्य तावत् सामुख्यम् अभजत। ट्रम्प इत्येतेन ईरानदेशेन समं वार्तार्थं प्रदत्तं बलम्। असौ उक्तवान् प्रवर्तमाने समये ईरानदेशः अधिकं तर्कसङ्गतम् अथ उत्तरदायित्वपरं व्यवहारं प्रदर्शयितुं कथञ्चित् सिद्धम् इति। आईसीसी T20 वर्ल्ड कप इत्येतस्यां प्रतियोगितायाम् अद्य भारतसमक्षं नामीबिया इत्येतस्य दलस्य सामुख्यं। स्वीयं विजयक्रमं यथावस्थं स्थापयितुं क्रीडाङ्गणे अवतरेत् अद्य भारतीयं दलम्। साम्प्रतं वार्ताः विस्तृतीकृताः। वित्तमन्त्रिपदासीना निर्मला सीतारामन्वर्या अद्य राज्यसभायाम् अर्थसङ्कल्पपत्रमुद्दिश्य जातायाः चर्चायाः क्रमे स्वपक्षतः प्रत्युत्तरं प्रदद्यात्। तावत् संसदः अर्थसङ्कल्पसत्रे एतस्मिन् लोकसभायाम् औद्योगिकसम्बन्धसंहिता संशोधनविधेयकमपि उपस्थापितं स्यात् इति सबलम् अनुमीयमानम्। केन्द्रीय गृहमन्त्री अमितशाहः अद्य नवदिल्ल्यां केरलराज्यस्य नवनिर्वाचितानां भाजपा इत्येतस्य दलस्य पार्षदानां कार्यशालां सम्बोधयेत्। एतस्याः कार्यशालायाः मुख्यम् उद्देश्यं भाजपा इत्येतस्य सङ्घटनस्य इतोपि सुदृढीकरणम् अस्ति। ईरानदेशस्य राष्ट्रपतिः मसूद पेजेश्कियान् इत्यसौ राष्ट्रव्यापी विरोधप्रदर्शनेभ्यः परम् अथ ततः पश्चात् च रक्तपातकार्य जातात् पश्चात् पीडितान् सर्वान् जनान् आलक्ष्य क्षमायाचनां विहितवान्। तेन विरोधप्रदर्शनक्रमिकस्य पाश्चात्यदुष्प्रचारतन्त्रस्य अपि काठोर्येण भर्त्सना विहिता। तेन इतोपि उक्तं यत् जनविरोधप्रदर्शनविरुद्धं प्रशासनस्य कार्यजातेन प्रपीडितानां सर्वतः सन्तप्तानां च जनानां गम्भीरं दुःखमसौ अवगच्छति इति। कांग्रेस दलीयः सांसदः इमरान मसूद इत्यसौ तावत् राहुल गान्धेः समर्थनं विहितवान्। असौ उक्तवान् यत् राहुल गान्धी वस्तुतः लोकसभायां सप्रमाणम् आरोपान् साधयितुं सज्जः आसीत्, परन्तु तस्मै तु वक्तुमेव अनुमतिः न दत्तं गता इति धिक्। भारतीय जनता पार्टी इत्येतस्य दलस्य प्रथितः प्रवक्ता सुधांशु त्रिवेदी विपक्षगतं समग्रमपि विरोधाचरणरीतिविरुद्धं भृशं प्रहृतवान्। तेन उक्तं यत् संसत्सत्रं तु वस्तुतः लोकतन्त्रस्य उच्चतममानदण्डानां प्रतीकभूतमस्ति, किन्तु राहुल गान्धेः आचरणं समग्रं किं वा तदीया भाषाशैली संसदीयमर्यादां दिनानुदिनं न्यूनतमस्तरं प्रति नयति इति। देश के संसद का सत्र चल रहा है। संसद का सत्र लोकतंत्र में उच्चतम मानकों के प्रतीक के रूप में माना जाता था, परंतु आज नेता प्रतिपक्ष राहुल गांधी जी के आचरण, भाषा और शैली उससे राजनीति और संसदीय मर्यादा को निकृष्टतम निम्नतम स्तरों तक ले जाने का बहुत निंदनीय कार्य हुआ है।
पश्चिमबङ्गाले राज्यस्य आसनसोलनगरात् भारतीय जनता पार्टी इत्येतस्य दलस्य विधायिकया अग्निमित्रा पॉल इत्येतया सह दुर्व्यवहारस्य प्रकरणं प्रकाशपथम् आयातमस्ति। एतस्मिन् विषये तृणमूल कांग्रेस इत्येतस्य दलस्य समर्थकाः आरोपिताः सन्ति। वस्तुतः न्यू एगरा इत्येतस्मिन् विधानसभाक्षेत्रे स्वके असौ जनसम्पर्कमुद्दिश्य गता आसीत्। तस्मिन्नेव काले तृणमूल कांग्रेस इत्येतस्य दलस्य समर्थकैः तस्याः विरोधः कृतः। सहैव अभद्रटिप्पण्यः अपि तद्विरुद्धं विहिताः। एतदालक्ष्य भारतीय जनता पार्टी तृणमूल कांग्रेस इत्येतयोः दलयोः कार्यकर्तृसमूहद्वये सङ्घर्षस्थितिः अपि उत्पन्ना जाता। तावत् इतोप्यधिकः आरोपः एषः यत् यदा अग्निमित्रा पॉल इत्येषा यदा सङ्घर्षस्थितेः शमनाय प्रयत्नं कुर्वती आसीत् तदापि तया सह दुर्व्यवहारः विरोधिदलीयसमूहेन विहितः। सर्वं घटनाक्रमम् एतम् अभिलक्ष्य पश्चिमबङ्गालराज्यस्य प्रतिपक्षगतः नेता शुभेन्दु अधिकारी इत्यसौ सबलमुक्तवान् यत् घटना हि एषा साक्षात् लोकतन्त्रविरुद्धम् आक्रमणसाम्यं भजते। तेन उक्तं यत् आगामिनिर्वाचनपरिणामगत पराजयभीतेः कारणात् अत्र राज्ये एवंविधाः घटनाः जायमानाः सन्ति इति। योगी प्रशासनेन गतदिने उत्तरप्रदेशे पूर्वापेक्षया साम्प्रतिकं बृहत्तमम् अर्थसङ्कल्पपत्रं तावत् प्रस्तुतं। मुख्यमन्त्रिणः योगी आदित्यनाथस्य नेतृत्वयुतेन प्रशासनेन ऐषमः अनुक्रमं दशमवारम् उत्तरप्रदेशविधानसभायां विकासपरम् अर्थसङ्कल्पपत्रं प्रस्तुतम्। वित्तमन्त्री सुरेशकुमार खन्ना इत्यसौ विधानसभायां 9,00,000,000 अपि अधिकराशियुतम् अर्थसङ्कल्पपत्रं प्रस्तुतवान्। ऐषमः अर्थसङ्कल्पपत्रे योगी प्रशासनेन यूनां, महिलानां, कृषकाणाम् अथ आधारभूतसंरचनायाः विकासं च अभिलक्ष्य विशेषतया चिन्तितमस्ति। एतदनु प्रदेशस्य प्रत्येकमपि जनः भूयोऽपि प्रतिवर्षं प्रायः 9,सहस्राधिकैकलक्ष राशेः धनदेयं प्राप्स्यति इति समाकल्यते। तत्रैव यूनां कृते पुनरपि महती मोदावहा सूचना तत्र। एतदनु वित्तमन्त्री घोषितवान् यत् प्रदेशे 10,00,000 युवभ्यः आजीविकावसराः अपि प्रदास्यन्ते इति। उत्तरप्रदेशस्य विधानसभायाम् ऐषमः वित्तीयवर्षाय अर्थसङ्कल्पपत्रस्य उपस्थापनायाः पश्चात् मुख्यमन्त्री योगी आदित्यनाथः राज्यविकासस्य अथ सामाजिककल्याणस्य लक्ष्यावाप्तये बलं प्रदत्तवान्। असौ कथितवान् यत् एतत् अर्थसङ्कल्पपत्रम् उत्तरप्रदेशस्य समग्रविकासमुद्दिश्य सज्जमस्ति, येन राज्यस्य प्रत्येकमपि वर्गः लाभान्वितः भविष्यति। बजट की मैं थीम कहूं तो यह सुरक्षित नारी, सक्षम युवा, खुशहाल किसान और रात को काम, तकनीकी निवेश से समृद्ध होता उत्तर प्रदेश के लिए समर्पित यह बजट 9 वर्ष के नवनिर्माण की एक नई गाथा को देशवासियों के सामने प्रस्तुत करता है। अपरत्र राजस्थानस्य वित्तमन्त्रिपदासीना दिया कुमारी अपि ऐषमः वित्तवर्षाय अर्थसङ्कल्पपत्रं प्रस्तुतवती। अत्र अर्थसङ्कल्पपत्रे आधारभूतसंरचना, राष्ट्रीय राजमार्ग, पेयजल प्रबन्धन, शिक्षा, चिकित्सा, स्वास्थ्योद्यौगिकविकासान् अभिलक्ष्य विशेषतया बलं प्रदत्तं गतमस्ति। वित्तमन्त्रिपदासीना दिया कुमारी उक्तवती यत् सीएम स्वरोजगार योजना तस्याः योजनायाः माध्यमेन 63,000 युवानः लाभं प्राप्स्यन्ति। तत्रैव उच्चकक्षायाम् अध्ययनरतेभ्यः प्रतिभाशाली विद्यार्थिभ्यः प्रायः 20,000 रूप्यकाणाम् अध्ययनसामग्रीपरा सहायता अपि प्रदास्यते। दिया कुमारी स्वीये भाषणे प्रतिपादितवती यत् विकसित राजस्थान एट 2047 इत्येतदर्थं यूनाम्, अन्नदातॄणाम् अथ नारीशक्तेः महत्त्वपूर्णां भूमिकां निध्याय अस्माकं प्रशासनेन सेवा समर्पण सुशासनार्थं प्राथमिकता प्रदत्ता अस्ति। दिल्लीस्थस्य भारतीय प्रौद्योगिकी संस्थानस्य दिल्ली प्रान्तस्थायाः संस्कृतभारत्याः च संयुक्ततत्त्वावधाने 10 दिवसीयानि 6 संस्कृतसम्भाषणशिबिराणि सफलतया आयोजितानि अभवन्। एतेषु शिबिरेषु एव अन्यतमे शिबिरे दिल्लीस्थस्य भारतीय प्रौद्योगिकी संस्थानस्य 300 संख्याकाः छात्राः प्रतिभागं विहितवन्तः। ऐषमः जनवरी मासस्य 31 दिनाङ्कात् आरब्धं शिबिरं हि एतत् फेब्रुवरी मासस्य 10 दिनाङ्कं यावत् अनुष्ठितम् अभवत्। तावद् एतेन हि संस्कृतशिबिरसञ्चालनपरेण उपक्रमेण एतत् सिद्धम् अभवत् यत् आधुनिकप्रविधिशिक्षणेन सह भारतीयायाः भाषापरम्परायाः अथ
सांस्कृतिकपरम्परायाः अपि विशिष्य समन्वयः सम्पूर्णतः सम्भवति इति। अवधातव्यमेतत् यत् संस्कृतशिक्षणोद्देश्यमात्रेण सहकृतैः एतैः शिबिरैः वस्तुतः विद्यार्थिषु शोधार्थिषु वा संस्कृतभाषां प्रति रुचिजागरणम्, आपीडमुक्त्या सह क्रीडामाध्यमेन अध्ययनम् अथ संस्कृतभाषायाः दैनिकसंवादभाषारूपेण स्थापनं च सम्भवति। मापिका किं? किं? मापिका माला किं? किं? माला अंकनी किं? किं? अंकनी। इस्राएल देशस्य प्रधानमन्त्री नेतन्याहु इत्यसौ संयुक्तराज्यामेरिकादेशस्य तावत् राष्ट्रपतिं डोनाल्ड ट्रम्प इत्येतं सम्मिलितवान्। अत्रान्तरे ट्रम्प इत्यसौ उक्तवान् यत् ईरानदेशेन समं वार्ताक्रमः आवश्यकः अस्ति। असौ उक्तवान् यत् प्रवर्तमाने समये ईरानदेशः अधिकं तर्कसङ्गतम् अथ उत्तरदायित्वपरं व्यवहारं प्रदर्शयितुं सर्वथा सिद्धं प्रतिभाति इति। सुदीर्घकालतः प्रवर्तमाने राजनीतिको ऊहापोहक्रमे बांग्लादेशे अद्य निर्वाचनम् आयोज्यमानमस्ति। अत्र निर्वाचने 12 कोटितः अपि अधिकमतदातारः स्वमताधिकारप्रयोगपुरस्सरं 34,200 प्रत्याशिनां राजनीतिकं भाग्यनिर्णयं करिष्यन्ति। एतस्मिन् निर्वाचनक्रमे मुख्या स्पर्धा BNP जमाते इस्लामी इत्येतयोः दलयोः मध्ये अस्ति। निर्वाचनपरा परिणामघोषणा तावत् श्वः एव करिष्यते इति विशेषः। तावत् तत्र बांग्लादेशस्य राजधानीभूतायाः ढाकानगर्याः मीरपुरक्षेत्रे जायमानात् संसदीयनिर्वाचनात् पूर्वं निर्वाचनप्रचारपराः कृष्णश्वेतवर्णीयाः पट्टिकाः स्थापिताः दृष्टिं गताः। वस्तुतः तत्र निर्वाचनक्रमे वर्णपराः पट्टिकाः सर्वथा निषिद्धाः सन्ति। भित्तिषु अथ प्रचारपरासु पट्टिकासु तत्र केवलः कृष्णवर्णपरः अथ श्वेतवर्णपरः लेखनचित्रणप्रदर्शनक्रमः एव अनुमतः अस्ति। एषः निर्णयः सम्यक् निष्पक्षप्रचारः यथा स्यात् तथा सुनिश्चेतुं तत्र जातः इति अवधेयास्पदम्। अनतिचिरमेव संयुक्तराज्यामेरिकादेशस्य सर्वतः प्रतिष्ठितेषु वार्तापत्रेषु अन्यतमे द वाशिङ्ग्टन् पोस्ट् इत्याख्ये वार्तापत्रे किं वा एतत् सम्बद्धस्य समवायस्य कार्यकर्तृवर्गे बृहत्स्तरीयं निष्कासनं जातम्। वस्तुतः समवायेन एतेन प्रतिशतं प्रायः 67 स्वीयाः कार्यकर्तारः निष्कासिताः। तत्र विशेषतः अन्ताराष्ट्रियवार्ताकक्षे अधिकतमकार्यकर्तृहानिः जाता। एतस्मात् निर्णयात् एशिया अरब प्रायद्वीपे इत्यादि महत्त्वपूर्ण वैश्विकक्षेत्रसम्बद्धाः प्रतिवेदनपराः प्रस्तुतयः क्षीणाः स्युः इति सबलम् आशङ्क्यमानम्। पत्रकाराणां कथनमस्ति यत् एवंविधे समये यदा विश्वं गम्भीरेभ्यः भूराजनीतिकसङ्कटेभ्यः ग्रस्तं तदा अन्ताराष्ट्रियसूचनासु क्षीणता चिन्ताम् अभिवर्धयति। नवदिल्ली, सिडनी, कायरो इत्येतत् सम्बद्धाभिकरणेषु कार्यरताः पत्रकाराः तावत् एतेन निष्कासनपरेण निर्णयेन विशिष्य कुप्रभाविताः सन्ति। निष्कासितेषु पत्रकारेषु कांग्रेसदलस्य सांसदस्य शशि थरूर् इत्यस्य पुत्रः ईशान थरूर् इत्यसौ अपि सम्मिलितः अस्ति। तावत् वाशिङ्ग्टन् पोस्ट् इत्येतस्य प्रबन्धनस्य कथनमस्ति यत् वार्तापत्रम् आर्थिकरूपेण स्थिरं कर्तुम् उपक्रमः एषः अस्ति, किन्तु अनेकवर्षपत्रकाराः एतद्धि असत्यं वैचारिकदुर्निर्णयं च प्रतिपादितवन्तः। वाशिङ्ग्टन् पोस्ट् इत्येतस्य अनेन बृहता पुनर्घटनेन वैश्विकसामाजिकसञ्चारजगति विवादः उत्पन्नः अस्ति यत् आङ्किकीययुगे पारम्परिकपत्रकारिताक्षेत्रमपि नूनं सङ्कटापन्नं वा इति। ICC T20 वर्ल्ड कप इत्येतस्यां प्रथितायां प्रतियोगितायाम् अद्य भारतसमक्षं नामीबिया इत्येतस्य दलस्य सामुख्यं स्यात्। एतस्यां हि स्पर्धायां स्वीयं विजयक्रमं यथावस्थं स्थापयितुं भारतीयं दलं क्रीडाङ्गणे सबलम् अवतरेत्। एतद्धि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।